Sharada, Sharada, Bhoja Vadana, Vadana. कदाचित् यदा अहं ब्रह्मचारी आसम् तदानीं नरसिंहवने अस्मत् परमगुरु परमेष्ठिगुरु परापरगुरूणाम् अधिष्ठानमन्दिरे अहम् अध्ययनं कुर्वन् आसम्। प्रत्यहं गुरुवर्याः अधिष्ठानमन्दिरदर्शनार्थम् आगच्छन्ति। अहं तस्मिन् समये तत्र अध्ययनं कुर्वन् गुरूणां दर्शनं कुर्वंश्च आसम्। एकस्मिन् दिने गुरवः तत्र समागत्य मन्दिरदर्शनं विधाय पुरतः नमस्कुर्वाणं माम् अप्राक्षुः। अद्य को वासरः इति अहमवोचम्। अद्य भानुवासरः इति तदा गुरवः भानुवासरे अरुणप्रश्नस्य पारायणम् अत्यन्तं प्रशस्तं भवति, त्वया प्रतिभानुवासरम् अरुणप्रश्नस्य पारायणं क्रियते वा न वा इति माम् अप्राक्षुः। तदा अहमवोचं मया नियमेन प्रतिभानुवासरं पारायणं न क्रियते इति। अनुपदमेव गुरवः अवोचन् अद्य प्रभृति प्रतिभानुवासरं त्वया नियमेन अरुणप्रश्नस्य पारायणं कर्तव्यम् इति। अहम् अनुपदमेव नमस्कारं विधाय गुरूणाम् आज्ञां शिरसि अधारयम्। तदानीं गुरवः अवोचन् इदानीमेव पारायणम् आरभस्व, वयम् अत्रैव उपविश्य शृणुमः इति। अनन्तरं मया सम्पूर्णस्यापि अरुणप्रश्नस्य पारायणं गुरूणां पुरतः कृतम्। तदनन्तरं गुरवः गुरुनिवासं प्रति जग्मुः। अनन्तरदिने पुनः यदा गुरवः दर्शनार्थं समागताः तदानीं माम् एवम् अवोचन् अद्य सोमवासरः, सोमवासरे स्वाध्यायब्राह्मणप्रश्नस्य पारायणं कर्तव्यम्, अतः इदानीं पारायणम् आरभस्व, वयम् अत्रैव उपविश्य शृणुमः इति। मया स्वाध्यायब्राह्मणप्रश्नस्य पारायणं कृतं। तत्र स्वाध्यायब्राह्मणप्रश्ने उपान्त्य अनुवाके अन्ते मन्त्रः एवमस्ति, नमो नमः शिशुकुमाराय नमः इति। अयं मन्त्रः यदा मया पठ्यमानः आसीत् तदानीं गुरवः अप्राक्षुः नमो नमः शिशुकुमाराय नमः इत्यत्र अन्ते श्रूयमाण नमः शब्दस्य कः स्वरः, किं तत्र स्वरितस्वरः उत उदात्तस्वरः इति। मया अनुपदमेव उक्तम् अत्र उदात्तस्वरः, नमो नमः शिशुकुमाराय नमः इति वक्तव्यम् इति। परन्तु तत्र मम कश्चन सन्देहः आसीत्,
मया तु अध्ययनकाले उदात्तस्वर एव तत्र अभ्यस्तः, परन्तु केचन तत्र स्वरितस्वरं पठन्ति, केषुचित् पुस्तकेष्वपि स्वरितस्वरः दृश्यते। अतः अहं गुरून् अप्राक्षम्, अहम् अभ्यासबलात् तत्र उदात्तस्वरमेव पठामि, परन्तु केषुचित् पुस्तकेषु स्वरितस्वरः दृश्यते, केचन स्वरितस्वरमपि पठन्ति, अतः अत्र स्वरनिर्णयः कथं कर्तव्यः इति। तदानीम् अनुपदमेव गुरुभिः आरण्यकशिक्षान्तर्गतः कश्चन श्लोकः अभिहितः। आरण्यके तु वाक्यान्ते उदात्तो नम उच्यते, नोपते वै महो जायसेभ्यः पूर्वो विगाः क्रमात् इति। अस्य श्लोकस्य अयमर्थः, आरण्यकभागे वाक्यान्ते यत्र यत्र नमःशब्दः पठ्यते तत्र सर्वत्रापि उदात्तस्वर एव पठनीयः इति, नमः इति। आरण्यके तु वाक्यान्ते उदात्तो नम उच्यते इति। परन्तु कानिचन स्थलानि विहाय इति अस्य श्लोकस्य अर्थः। कानि स्थलानि विहाय इत्युक्ते तत्र तानि स्थलानि परिगणितानि सन्ति, नोपते वै महो जायसेभ्यः पूर्वो विगाः क्रमात् इति। प्रथमतः उपते नमः इत्यत्र यद्यपि वाक्यान्ते नमःशब्दः श्रूयते, तत्र श्रूयमाणः नमःशब्दः स्वरितस्वरक एव पठनीयः इति। उपते नमः इति, न तु उपते नमः इति, तथा न पठनीयः, उपते नमः इत्येव पठनीयः। अनन्तरम् उपते वै, वै इत्युक्ते विश्वरूपाय वै नमो नमः इति। एवं महो इति, महो नमो नमः इत्यत्रापि स्वरितस्वरः पठनीयः, महो नमो नमः इति। अनन्तरं जाय इति, जाय इत्युक्ते महाराजाय नमः इति, तत्रापि स्वरितस्वरः पठनीयः। से इत्यस्ति, से इत्युक्ते सुतरसितरसे नमः इति, स्थलं से इत्यनेन ग्राह्यम्। अनन्तरं विगाः क्रमात् इत्युक्तं, विगाः इत्युक्ते मन्त्रब्राह्मणप्रश्ने विगा इन्द्रविचरन् स्पाशयस्व इत्यस्मिन् अनुवाके सकृत्ते अग्ने नमः, द्विस्ते नमः, त्रिस्ते नमः, चतुस्ते नमः इत्यादि वाक्येषु बहुवारं नमःशब्दः वाक्यान्ते श्रूयते, तत्र श्रूयमाणः नमःशब्दः स्वरितस्वरक एव पठनीयः इति। यत्र आरण्यकभागे वाक्यान्ते नमःशब्दस्य स्वरितस्वरः पठनीयः तादृशानि स्थलानि अत्र परिगणितानि सन्ति, इमानि स्थलानि विहाय अन्यत्र सर्वत्रापि आरण्यकभागे वाक्यान्ते नमःशब्दः उदात्त स्वरक एव पठनीयः इति तदानीं गुरवः उपादिक्षन्। तदानीं मम स्वरविषयकः यः संशयः आसीत् तं संशयं गुरवः एवं पर्यहार्षुः, तावत्पर्यन्तम् अहम् अभ्यासबलात् तत्र उदात्तस्वरं पठन् आसम्, गुरूणाम् उपदेश अनन्तरं मया सम्यक्तया विवेकः लब्धः आसीत्, कुत्र स्वरितस्वरः पठनीयः, कुत्र उदात्तस्वरः पठनीयः इत्ययं विवेकः गुरूणाम् उपदेश अनन्तरं मया लब्धः आसीत्। अतः
ವೇದೇಶು ವೇದಾಂಗೇಶು ಚ ಮಹದ್ವೈದುಷ್ಯಂ ಏತಾದೃಶಂ ವೈದುಷ್ಯಂ ಅಸ್ಮದ್ಗುರುಷು ದ್ರಷ್ಟುಂ ಶಕ್ಯತೆ. ಏವಮೇವ ಕದಾಚಿತ್ ಪೂಜಾಯಾಂ ಚಂದ್ರಮಣೀಶ್ವರ ಪೂಜಾಯಾಂ ಅಸ್ಮಾಭಿಃ ತೈತ್ರಿಯ ಸಂಹಿತಾಯಾಂ ದ್ವಿತೀಯ ಕಾಂಡೇ ಪಂಚಮ ಪ್ರಶ್ನೆ ಏಷ ವೈ ದೇವ ರಥೋ ಯದ್ದರ್ಶ ಪೂರ್ಣಮಾಸೌ ಇತ್ಯನುವಾಕಸ್ಯ ಕ್ರಮಪಾಠಃ ಪಠಿತಃ ಆಸೀತ್. ತದನಂತರ ದಿನೇ ಯದಾ ಅಹಂ ಗುರುಣಾಂ ದರ್ಶನಾರ್ಥಂ ಅಗಚ್ಛಂ ತದಾನೀಂ ಗುರವಃ ಅಪ್ರಾಕ್ಷುಃ ಹ್ಯಃ ತ್ವಯಾ ಏಷವೈ ದೇವರಥಃ ಇತ್ಯನುವಾಕಸ್ಯ ಕ್ರಮಪಾಠಃ ಉಕ್ತಃ. ತಸ್ಮಿನ್ ಅನುವಾಕೆ ದರ್ಶಪೂರ್ಣಮಾಸೌ ಇತಿ ಶಬ್ದಃ ಕತಿವಾರಂ ಪಠಿತಃ ಇತ್ಯಪ್ರಾಕ್ಷುಃ. ಮಯಾ ತು ತಸ್ಯ ಅನುವಾಕಸ್ಯ ಕಂಠಸ್ಥೀಕರಣಂ ಕೃತಂ. ತತ್ರ ಕತಿವಾರಂ ಅಯಂ ಶಬ್ದಃ ಪಠಿತಃ ಇತಿ ತು ನೈವ ಚಿಂತಿತಂ ಕದಾಪಿ. ಅನುಪದಮೇವ ಮಯಾ ತಸ್ಯ ಪರಿಗಣನಂ ಆರಬ್ಧಂ ಏಷ ವೇದೇ ವರ್ಥೋ ಯದ್ದರ್ಶ ಪೂರ್ಣಮಾಸೋ ಯೋದರ್ಶ ಪೂರ್ಣಮಾಸ ವಿಶ್ವಾ ಸೋಮೇ ನೇಜತೆ ಇತ್ಯಾದಿನ ತಸ್ಯ ಪರಿಗಣನಂ ಆರಬ್ಧಂ ಆಸೀತ್. ಅನುಪದಮೇವ ಗುರುಭಿಃ ಯುಕ್ತಂ ತತ್ರ ಪರಿಗಣನಂ ಮಾಸ್ತು ತೇನ ಮಹಾನ್ ಸಮಯಃ ಭವತಿ. ತತ್ರ ಏಕೋನವಿಂಶತಿ ವಾರಂ ಸಹ ಶಬ್ದಃ ಪಠಿತಃ ಅಸ್ತಿ. ಇದಾನೀಂ ತ್ವಂ ಗತ್ವಾ ತಸ್ಯ ಪರಿಗಣನಂ ಕುರು ಇತ್ಯವೋಚನ್. ಅನಂತರಂ ಅಹಂ ಗತ್ವಾ ತಸ್ಯ ಪರಿಗಣನಂ ಅಕಾರ್ಷಂ. ತತ್ರ ಏಕೋನವಿಂಶತಿ ವಾರಂ ದರ್ಶಪೂರ್ಣಮಾಸೌ ಇತಿ ಶಬ್ದಃ ಪಠಿತಃ ವರ್ತತೆ. ಅತಃ ಏತಾದೃಶಂ ವೇದೇಷು ತೇಷಾಂ ವೈದುಷ್ಯಂ. ಅತಃ ಇದಂ ಯತ್ ಲಕ್ಷಣಮಸ್ತಿ ವೇದವೇದಾಂಗ ಪಾರಗಃ ಇತಿ ಇದಂ ಜಗದ್ಗುರುಷು ಏವ ದ್ರಷ್ಟುಂ ಶಕ್ಯತೆ. ಒಂದು